अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। वाणिज्यिककरविषये संयुक्तराज्यामेरिकीये आपणे संघर्षस्थितिः। S&P नैस्डैक् इत्यत्र महती अपचितिः। फेडरल इति रिजर्व इत्येतेन कथितं मन्दगतिं प्राप्तुं शक्नोति संयुक्तराज्यामेरिकादेशस्य आर्थिकविकासः। मध्यप्रदेशस्य नीमचस्थले अद्य CRPF इत्येतस्य केन्द्रीयारक्षितारक्षिबलसैन्यप्रयाणदिवससमारोहः अत्र आयोज्येत। गृहमन्त्री अमितशाहः सैन्यप्रयाणे भवेत् सम्मिलितः। वीरबलिदानिभ्यः असौ प्रदद्यात् श्रद्धाञ्जलिम्। वक्फ इत्याख्ये विधिप्रकरणे अद्य अपि आचर्येत शीर्षन्यायालये वादश्रवणम्। कतिपयधाराः आलक्ष्य मध्यवर्त्यादेशप्रवर्तने विचारः भवेत्। विधेः विरोधे जाते हिंसाप्रकरणे उच्चतमन्यायालयेन प्रकटिता चिन्ता। मुर्शिदाबाद हिंसायाः अनन्तरं भाजपादलेन ममता प्रशासनम् आलक्ष्य कृतः वाक्प्रहारः। सहायताशिबिरेषु वर्धमानां हिन्दुशरणार्थिसङ्ख्याम् अधिकृत्य प्रकटिता चिन्ता। आरक्षिमहानिदेशकस्य पीडितैः समं मेलनविषये अपि उत्थापिताः प्रश्नाः। अथ पटनानगरे अद्य महासंयुतेः मन्त्रणा। बिहारनिर्वाचनाय मुख्यमन्त्रिणां रणनीत्यासनावण्टनविषयेषु भवेद् विचारः। तेजस्वी यादवस्य वक्तव्यं। सुदृढा महासंयुतिः। साम्प्रतं वार्ताः विस्तृतीकृताः। वाणिज्यिककरविषये संयुक्तराज्यामेरिकीये आपणे संघर्षस्थितिः जायमाना अस्ति। तत्र हि S&P नैस्डैक् इत्यत्र महती अपचितिः अपि अंकिता। तावत् फेडरल रिजर्व इत्येतेन उक्तं यत् संयुक्तराज्यामेरिकादेशस्य आर्थिकविकासः इतोपि तावत् मन्दगतिं प्राप्तुम् अर्हति इति। केन्द्रीय गृहमन्त्री अमित शाह अद्य मध्यप्रदेशस्य नीमचस्थले आयोज्यमाने CRPF इत्येतस्य केन्द्रीयारक्षितारक्षिबलस्य सैन्यप्रयाणदिवससमारोहे मुख्यातिथित्वेन सम्मिलिता भवेत्। अत्रान्तरे गृहमन्त्री अमित शाहः सैन्यप्रयाणे अपि सम्मिलिता भवेत् तथा वीरबलिदानिभ्यः श्रद्धाञ्जलिं समर्पयेत्। वक्फ संशोधित विधेः विरुद्धं समक्षम् उपस्थापितां याचिकाम् आलक्ष्य ह्यः उच्चतमन्यायालये वादश्रवणं जातम्। मुख्यन्यायाधीशस्य संजीव खन्ना इत्येतस्य, न्यायाधीशस्य PV सञ्जयकुमारस्य, न्यायाधीशस्य KV विश्वनाथन् इत्येतस्य च पीठिका एतस्मिन् प्रकरणे वादश्रवणं करोति इति अवधातव्यम्। वक्फ संशोधित विधेः विरुद्धं समक्षम् उपस्थापितायाः याचिकायाः पक्षविषयम् अङ्गीकृत्य अधिवक्ता कपिल सिब्बल इत्यसौ स्वतर्कान् उपस्थापितवान्। कपिल सिब्बल इत्यसौ अवदत् यत् विधेः एतस्य अधिकाधिकप्रावधानं संविधानगतस्य 26 अनुच्छेदस्य साक्षात् उल्लङ्घनमस्ति। अथ एतस्मिन् विषये उच्चतमन्यायालयेन उक्तं यत् हिन्दुजनान् उद्दिश्य अपि एवमेव भवति। पश्चिमबङ्गालराज्ये मुख्यमन्त्रिपदासीना ममता बनर्जी इत्यसौ राज्यस्य इमामादिभिः मुस्लिमसमुदायस्य प्रतिनिधिभिः सह संवादपरम् उपवेशनम् अनुष्ठितवती। ध्यातव्यमस्ति यत् ममता बनर्जी नेतृत्वयुतस्य प्रशासनस्य किं वा तृणमूल कांग्रेस् इत्येतस्य दलस्य विरोधः तावत् संसदि वक्फ विधेयक विचारक्रमे अपि प्रबल आक्षेपपुरस्सरं समक्षमागतः आसीत्। इतः परं पश्चिमबङ्गालराज्ये सम्बद्धां हिंसाम् अवरोद्धुं सर्वथा असफलं ममता बनर्जी नेतृत्वयुतं प्रशासनं हिंसास्थित्यर्थं न स्वस्य अपितु केन्द्रप्रशासनस्य एव दोषभाक्त्वं प्रकटयति। ममता बनर्जी इत्येतस्याः एतस्मिन् विषये निरर्गलं वक्तव्यमस्ति यत् सुरक्षायाः समग्रमपि उत्तरदायित्वं केन्द्रप्रशासनेन एव ऊह्यं भवति, अत्र न राज्यप्रशासनस्य कथमपि दोषः इति। केन्द्रीयमन्त्री पश्चिमबङ्गाल भाजपादलस्य अध्यक्षः च सुकान्त मजूमदारः मुर्शिदाबादस्य हिंसापीडितैः अथ भाजपादलस्य नेतृभिः समं कोलकातानगरे स्थितम् आरक्षिमहानिदेशककार्यालयं प्राप्य विरोधप्रदर्शनं कृतवान्।
पश्चिमबङ्गाले राज्ये जायमानं हिंसाप्रकरणम् अवलम्ब्य भाजपा इत्येतस्य दलस्य नेत्रा शहजाद पूनावाला इत्येतेन ममता बनर्जी नेतृत्वयुतं राज्यप्रशासनं साक्षेपं पृष्टं यदपि ममता बनर्जी इत्यसौ केवलं मुस्लिमजनेभ्यः एव मुख्यमन्त्रिपदं बिभर्ति इति। राज्ये हिन्दुजनाः सततं ताडिताः पीडिताः च सन्ति, तान् उद्दिश्य दुष्कृत्यानां हत्यानां च अनारतं तर्जनाः प्राप्यन्ते। सत्यपि दुःस्थित्याम् एतस्यां ममता बनर्जी इत्येतस्याः पार्श्वे पीडितैः हिन्दुजनैः सह मेलनस्य समयः नास्ति, परन्तु तस्याः पार्श्वे इमामादिभिः मुस्लिमजनप्रतिनिधिभिः सह मेलनाय समयाभावः कथमपि नास्ति इति धिक्। ममता बनर्जी क्या पूरे पश्चिम बंगाल की मुख्यमंत्री है या केवल एक समुदाय विशेष की? और क्या माँ माटी मानुष सिर्फ मुस्लिम बन चुका है? ममता बनर्जी के पास मुर्शिदाबाद और पश्चिम बंगाल में जो प्रताड़ित हिंदू है, जिनको पलायन करना पड़ा, जिनको टारगेटिंग की गई, जिनके घर जलाए गए, जिनको काटा मारा गया दास परिवार को, जिनको पॉइजन डाला गया पानी में, उनसे मिलने की फुर्सत नहीं है। जिनको रेप की धमकियां मिली, उनसे मिलने की फुर्सत नहीं है। मिली तो मौलानाओं से मिली और कहती है वहां पर कि दंगाई बाहर से आए हैं, कहती है वहां पर कि केंद्र जिम्मेदार है, सुनियोजित दंगे थे। कानून व्यवस्था तो बंगाल में आप देखती है ममता बनर्जी, और दंगाइयों को बचाने के लिए किस प्रकार का कुतर्क करेंगे आप? गान्धिपरिवारः साम्प्रतं समस्यापन्नः अस्ति। नेशनल हेराल्ड इत्याख्ये प्रकरणे गान्धिपरिवारः अथ भूमिभ्रष्टाचारप्रकरणे रॉबर्ट् वाड्रा इत्येषः अपि प्रवर्तननिदेशालयस्य दृष्टौ। स्वीयनेतॄणां विरोधे ईदृशं भ्रष्टाचारप्रकरणं दृष्ट्वा खिन्नमनः कांग्रेसदलं सम्पूर्णे अपि देशे प्रदर्शनं करोति। ध्येयास्पदमस्ति यत् नेशनल हेराल्ड इत्याख्ये प्रकरणे प्रवर्तननिदेशालयेन सोनिया गान्धी, राहुल गान्धी च आरोपित्वेन प्रतिपादितौ अथ प्रकरणेन सम्बद्धम् आरोपपत्रं दिल्लीस्थिते राउज एवेन्यू इत्याख्ये न्यायालये प्रस्तुतम्। उक्तप्रकरणे एप्रिल मासस्य 25तमे दिनाङ्के वादश्रवणं भविष्यति। नेशनल हेराल्ड इत्याख्ये प्रकरणे सोनिया गान्धेः, राहुल गान्धेः अथ अन्येषां विरोधे प्रवर्तननिदेशालयस्य आरोपपत्रम् आलक्ष्य कांग्रेसदलेन विरोधः प्रदर्शितः अस्ति। अत्र प्रकरणे केन्द्रीयमन्त्री अश्विनी वैष्णवः असन्तोषं प्रकटितवान् अथ उक्तवान् यत् एषा निम्नस्तरीया राजनीतिः अस्ति। एतत् नैव राजनीतिकं प्रकरणं, प्रत्युत भ्रष्टाचारप्रकरणम्। अथ कांग्रेसदलेन प्रकरणस्य उत्तरदायित्वं निभालनीयमेव। बिहारे विधानसभा निर्वाचनमालक्ष्य राजनीतिकगतिविधयः तीव्राः जायमानाः सन्ति। एतस्मिन् प्रसङ्गे पटनानगरे अद्य महासंयुतेः मन्त्रणा आचरिता स्यात्। अत्रान्तरे मुख्यमन्त्रिणः नाम तदनुगुणरणनीत्यासनावण्टनविषयेषु अपि तत्र विचारः भवेत्। तावत् तेजस्वी यादवस्य वक्तव्यमस्ति यत् महासंयुतेः स्थितिः साम्प्रतं सुदृढा अस्ति इति। संस्कृतं न हि केवलं भाषा, प्रत्युत भारतीयसभ्यतायाः आत्मतत्त्वस्वरूपा। एतस्यैव वैभवं समाजे प्रसारयितुं संस्कृतभारती इत्येषा संस्था दिल्लीस्थितायाः संस्कृत अकादेमी इत्येतस्याः सहयोगेन संस्कृतसम्भाषणशिबिराभियानाख्यम् एकम् ऐतिहासिकम् उपक्रमं समारभते। एतदनु एप्रिल मासस्य 23 दिनाङ्कतः मे मासस्य 3 दिनाङ्कं यावत् दिल्लीप्रान्तस्य विभिन्नेषु क्षेत्रेषु 8,100,000 संस्कृतसम्भाषणशिबिराणाम् आयोजनं भविष्यति, यत्र लक्षशः जनाः सहभागितां करिष्यन्ति। अत्र एकैकप्रतिभागिने 10 दिनानि यावत् आहत्य 20 होरात्मकं संस्कृतसम्भाषणप्रशिक्षणं प्रदास्यते। शिबिरे सहभागितार्थं संस्कृताध्ययनेच्छुकाः www.samskritabharati.in इति तस्मिन् वेबफलके पञ्जीकरणं कर्तुं शक्नुवन्ति उत 9220915556 इत्येतस्मिन् सम्पर्कसूत्रे दूरभाषमपि कर्तुं शक्नुवन्ति। एतस्मिन् विषये गतदिने वार्ताहरसम्मेलनं समाचरितं, यत्र दिल्लीप्रान्तस्य सांसदः मनोज तिवारी इत्येषः, विधायकः कपिलमिश्रः, संस्कृतभारत्याः अखिलभारतीयसङ्घटनमन्त्री जयप्रकाशगौतमः, दिल्लीप्रान्तस्य अध्यक्षः डॉक्टर वागीश भट्टः च संस्कृतसम्भाषणाभियानं समर्थितवन्तः अथ स्वीयविचारानपि संविभाजितवन्तः। 20 देशेषु संस्कृतभारत्याः कार्यमस्ति, किन्तु दिल्लीप्रान्तस्य कार्यकर्तारः एवं चिन्तितवन्तः कि एतत् तु राजधानी सर्वेषां दृष्टिदेहल्यां भवति, किन्तु विभिन्नप्रकारकाणि वाक्यानि जनानां द्वारा आगच्छन्ति। संस्कृतमेवम् अस्ति, संस्कृतं तथा अस्ति, किन्तु वास्तविकं संस्कृतं कथम् अस्ति यावत् पर्यन्तं वयं न दर्शयामः
तावत् पर्यन्तं स्वीकृतिः न भवति। एकदृष्ट्या तु सङ्घटनशक्तिः अपि दर्शनीया संस्कृतक्षेत्रे। तदर्थम् एकसहस्राष्ट्रशिबिराणि यत्र कार्यकर्तारः कुर्वन्ति तो संभाषणमपि करिष्यन्ति, अनन्तरं सामूहिकसमापनं भविष्यति। तो 63,000 35,000 जनाः भवन्ति, इतः एकः ध्वनिः गच्छति तो सम्पूर्णभारते संस्कृतध्वनिः भविष्यति। एतावत् चिन्तनम् अस्ति। का सौभाग्य है, दिल्ली की मुख्यमंत्री महोदया ने ये निर्णय लिया कि जब संस्कृत भारती इतना अद्भुत आयोजन कर रही है तो संस्कृत अकादमी को इसका हिस्सा बनना चाहिए। 10 दिन में 1008 जगहों पर शिविर लगाकर संस्कृत को सिखाया जाएगा देश की राजधानी में। अपने आप में ये ऐतिहासिक प्रयास है, अनूठा प्रयास है, अद्भुत प्रयास है। बहुत बहुत नमन और आभार संस्कृत भारती का। ये भी निश्चित है कि वो दिन भी दूर नहीं, अगर इस प्रकार के संकल्प के साथ प्रयास चलते रहे तो वो दिन भी दूर नहीं जब संस्कृत पुनः अपने परम वैभव को प्राप्त करेगी। ये केवल भाषा ही नहीं बल्कि भारतीय संस्कृति जो परंपरा है, दर्शन है, सब में इसका बहुत आधार है। अस्मदीये देशे अनेकस्थानानि सन्ति यानि धार्मिकदृष्ट्या एव न विशिष्टानि, प्रत्युत स्वीयसौन्दर्यकारणादपि पर्यटकाणां मनांसि एतानि मोहयन्ति। एतादृशेषु एव स्थानेषु एकतममस्ति केरलराज्यस्य कोल्लम क्षेत्रे अवस्थितं जटायु प्राकृतिकम् उद्यानं। वस्तुतः मन्यते यत् धृष्टेन रावणेन यदा मातुः सीतायाः अपहरणार्थम् आयासितमासीत् तदा जटायुविरुद्धं तदीययुद्धमभवत्। अथ तेन तस्मिन्नेव क्रमे जटायुपक्षयोः कर्तनं विहितम्, अथ कर्तितं पक्षद्वयं च एतत् स्थलीये एव पर्वते पतितं। साम्प्रतं भव्येन धार्मिकपर्यटनस्थलरूपेण स्थानविशेषः एव एषः विकसितः अस्ति, यत्र जगतः सर्वतः बृहती जटायुप्रतिमा अपि स्थापिता अस्ति। क्रिकेट प्रतियोगितासु प्रसिद्धे इंडियन प्रीमियर लीग इत्याख्ये समायोजने ह्यः डेल्ही कैपिटल्स राजस्थान रॉयल्स इत्येतयोः दलयोः मिथः रोमाञ्चमयी स्पर्धा जाता, यत्र डेल्ही कैपिटल्स इत्येतत् दलं राजस्थान रॉयल्स इत्येतत् दलं विशिष्टकन्दुकक्षेपचक्रे पराजितवत्। तत्र स्पर्धाक्रीडकरूपं सम्मानं मिचेल स्टार्क इत्यसौ समर्जितवान्। अद्य तावत् मुम्बै इंडियन्स इत्येतस्य दलस्य सामुख्यं सनराइजर्स हैदराबाद इत्येतत् दलविरुद्धं भवेत्। बिहारराज्येन ऐषमः जूनमासस्य प्रथमदिनाङ्कात् दशमदिनाङ्कं यावत् राजगीरस्थले कबड्डी-क्रीडायाः विश्वचषकप्रतियोगिता समायोजयिष्यते। वस्तुतः बिहारराज्ये द्वितीयवारं महिलावर्गीया कबड्डी-क्रीडागता विश्वचषकप्रतियोगिता समायोजिता भविष्यति। एतदेव आलक्ष्य अनुबन्धज्ञापने एकस्मिन् अचिरादेव हस्ताक्षराणि अपि जातानि। ध्यातव्यमस्ति यत् एतस्यां प्रतियोगितायां भारत, ईरान, बांग्लादेश, नीदरलैंड, जापान, पोलैंड, युगांडा, केन्या, हंगरी, थाईलैंड, नेपाल, जर्मनी, अर्जेंटीना देशानां महिलादलानि भागं भजिष्यन्ति। क्रिकेट क्रीडायाः निकषस्पर्धेतिहासस्य सफलतमः द्रुतकन्दुकक्षेपकः जेम्स एंडरसन इत्यसौ क्रिकेट क्षेत्रे स्वकीयप्रशंसनीयं योगदानमनुसृत्य इंग्लैंड इत्येतस्य सर्वोच्चसम्मानेन पुरस्कृतः। तस्मै नाइटहुड इत्याख्यः गौरवप्रदः उपाधिः प्रादीयत। जेम्स एंडरसन इत्येतेन गते एव वर्षे स्वकीया अन्तिमा निकषस्पर्धा वेस्ट इंडीज दलविरुद्धं प्रसिद्धे लॉर्ड्स क्रिकेट क्रीडाङ्गणे खेलिता आसीत्। असौ स्वकीये क्रीडनावधिके जीवने क्रिकेट क्रीडायाः 88 निकषस्पर्धाः खेलितवान्। जगति न कश्चित् कन्दुकक्षेपकः तस्मात् अधिकनिकषस्पर्धाः तावत् क्रीडितवान्। एंडरसन इत्यसौ तावत् क्रिकेट क्रीडायाः निकषस्पर्धासु 4,700 संख्याकान्, एकदिवसीयस्पर्धासु 69,200 संख्याकान्, 20 प्रति 20 स्पर्धासु च 18 संख्याकान् क्रीडकान् बहिष्कृतवान्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।